द्वादश ज्योतिर्लिङ्गानि सौराष्ट्रे सोमनाथं च श्रीशैलमल्लिकार्जुनम् उज्जय्यां महाकालमोङ्कारममलेश्वरम् परल्यां वैद्यनाथं च डाकिनीनां भीमशङ्करम् सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमी तटे हिमालये तु केदारम् कुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठन् नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति एतेषां दर्शनादेव पातकं नैव तिष्ठति कर्मक्षयो भवेत् तस्य यस्य तुष्टो महेश्वरः। सौराष्ट्रे सोमनाथं च श्रीशैलमल्लिकार्जुनम् उज्जय्यां महाकालमोङ्कारमलेश्वरम् परल्यां वैद्यनाथं च डाकिनीनां भीमशङ्करम् सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमी तटे हिमालये तु केदारम् कुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठन् नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति एतेषां दर्शनादेव पातकं नैव तिष्ठति कर्मक्षयो भवेत् तस्य यस्य तुष्टो महेश्वरः। सौराष्ट्रे सोमनाथं च श्रीशैलमल्लिकार्जुनम् उज्जय्यां महाकालमोङ्कारमलेश्वरम् परल्यां वैद्यनाथं च डाकिनीनां भीमशङ्करम् सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमी तटे हिमालये तु केदारम् कुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठन् नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति एतेषां दर्शनादेव पातकं नैव तिष्ठति कर्मक्षयो भवेत् तस्य यस्य तुष्टो महेश्वरः। सौराष्ट्रे सोमनाथं च श्रीशैलमल्लिकार्जुनम् उज्जय्यां महाकालमोङ्कारमलेश्वरम् परल्यां वैद्यनाथं च डाकिनीनां भीमशङ्करम् सेतुबन्धे तु रामेशं
नागेशं दारुकावने वाराणस्यात्तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं खुश्वेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठन् नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति एतेषां दर्शनादेव पातकं नैव तिष्ठति कर्मक्षयो भवेत् तस्य यस्य तुष्टो महेश्वराः सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जय्यां महाकालमोङ्कारमलेश्वरम् परल्यां वैद्यनाथं च डाकिनीनां भीमशङ्करम् सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यात्तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं खुश्वेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठन् नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति एतेषां दर्शनादेव पातकं नैव तिष्ठति कर्मक्षयो भवेत् तस्य यस्य तुष्टो महेश्वराः सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जय्यां महाकालमोङ्कारमलेश्वरम् परल्यां वैद्यनाथं च डाकिनीनां भीमशङ्करम् सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यात्तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं खुश्वेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठन् नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति एतेषां दर्शनादेव पातकं नैव तिष्ठति कर्मक्षयो भवेत् तस्य यस्य तुष्टो महेश्वराः सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जय्यां महाकालमोङ्कारमलेश्वरम् परल्यां वैद्यनाथं च डाकिनीनां भीमशङ्करम् सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यात्तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं खुश्वेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठन् नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति
एतेषां दर्शनादेव पातकं नैव तिष्ठति कर्मक्षयो भवेत् तस्य यस्य तुष्टो महेश्वराः सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालमोङ्कारमल्लेश्वरम् परल्यां वैद्यनाथं च डाकिनीनां भीमशङ्करम् सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यात्तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं खुश्वेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठन् नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति एतेषां दर्शनादेव पातकं नैव तिष्ठति कर्मक्षयो भवेत् तस्य यस्य तुष्टो महेश्वराः सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालमोङ्कारमल्लेश्वरम् परल्यां वैद्यनाथं च डाकिनीनां भीमशङ्करम् सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यात्तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं खुश्वेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठन् नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति एतेषां दर्शनादेव पातकं नैव तिष्ठति कर्मक्षयो भवेत् तस्य यस्य तुष्टो महेश्वराः सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालमोङ्कारमल्लेश्वरम् परल्यां वैद्यनाथं च डाकिनीनां भीमशङ्करम् सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यात्तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं खुश्वेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठन् नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति एतेषां दर्शनादेव पातकं नैव तिष्ठति कर्मक्षयो भवेत् तस्य यस्य तुष्टो महेश्वराः सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालमोङ्कारमल्लेश्वरम्
परल्यां वैद्यनाथं च डाकिनीनां भीमशङ्करम् सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यात्तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं खुश्वेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठन् नरः सप्तजन्म कृतं पापं स्मरणेन विनश्यति एतेषां दर्शनादेव पातकं नैव तिष्ठति कर्मक्षयो भवेत् तस्य यस्य तुष्टो महेश्वराः इति 12 ज्योतिर्लिङ्गानि संवर्ताग्नितटित प्रदीप्त कनक प्रस्पर्धितेजोमयम् गम्भीरध्वनिमिश्रितोग्रदहन प्रोद्भासिताम्राधरम् अर्धेन्दुद्युतिलोलपिङ्गलजटाभारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखशूलिनः कालभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणम् कर्णोद्भासितभोगिमस्तकमणिप्रोद्भिन्नदंष्ट्राङ्कुरम् सरपप्रोत्तकपालशुक्तिशकलव्याकीर्णसञ्चारगम् वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम् प्रालेयाचलचन्द्रकुन्दधवलं गोक्षीरफेनप्रभम् भस्माभ्यक्तमानङ्गदेहदहनज्वालावलीलोचनम् ब्रह्मेन्द्रादिमरुद्गणैः स्तुतिपरैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थानोन्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भ्रूवीक्षेपकटाक्षवीक्षणलसत्सक्तकर्णोत्पलं स्निग्धं बिम्बफलाधरप्रहसितं नीलालकालङ्कृतम् वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम् व्यक्ताव्यक्तगुणेतरं सुविमलं षट्त्रिंशत्तत्त्वात्मकं तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः वन्दे तामसवर्जितं त्रिनयनं सूक्ष्मातिसूक्ष्मात् परम् शान्तं पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम् संवर्ताग्नितटित प्रदीप्त कनक प्रस्पर्धितेजोमयम् गम्भीरध्वनिमिश्रितोग्रदहन प्रोद्भासिताम्राधरम् अर्धेन्दुद्युतिलोलपिङ्गलजटाभारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखशूलिनः कालभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणम्
कर्णोद्भासित भोगिमस्तकमणि प्रोद्भिन्नदंष्ट्राङ्कुरम् सरपप्रोतकपाल शुक्तिशकल व्याकीर्ण संसारगम् वन्दे दक्षिणमीश्वरस्य कुटिल भ्रूभङ्गरौद्रं मुखम् प्रालेयाचल चन्द्रकुन्दधवलं गोक्षीरफेन प्रभम् भस्माभ्यक्तमानङ्गदेहदहन ज्वालावलीलोचनम् ब्रह्मेन्द्रादिमरुद्गणैः स्तुतिपरैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणलसत्सक्तकर्णोत्पलम् स्निग्धं बिम्बफलाधर प्रहसितं नीलालकालङ्कृतम् वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम् व्यक्ताव्यक्तगुणेतरं सुविमलं षट्त्रिंशत्तत्त्वात्मकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः वन्दे तामसवर्जितं त्रिनयनं सूक्ष्मातिसूक्ष्मात् परम् शान्तं पञ्चममीश्वरस्य वदनं खव्यापि तेजोमयम् संवर्ताग्नितटित प्रदीप्त कनक प्रस्पर्धितेजोमयम् गम्भीरध्वनिमिश्रितोग्रदहन प्रोद्भासिताम्राधरम् अर्धेन्दुद्युतिलोलपिङ्गलजटाभारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखशूलिनः कालभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणम् कर्णोद्भासित भोगिमस्तकमणि प्रोद्भिन्नदंष्ट्राङ्कुरम् सरपप्रोतकपाल शुक्तिशकल व्याकीर्ण संसारगम् वन्दे दक्षिणमीश्वरस्य कुटिल भ्रूभङ्गरौद्रं मुखम् प्रालेयाचल चन्द्रकुन्दधवलं गोक्षीरफेन प्रभम् भस्माभ्यक्तमानङ्गदेहदहन ज्वालावलीलोचनम् ब्रह्मेन्द्रादिमरुद्गणैः स्तुतिपरैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकम् व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणलसत्सक्तकर्णोत्पलम् स्निग्धं बिम्बफलाधर प्रहसितं नीलालकालङ्कृतम् वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम् व्यक्ताव्यक्तगुणेतरं सुविमलं षट्त्रिंशत्तत्त्वात्मकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः वन्दे तामसवर्जितं त्रिनयनं सूक्ष्मातिसूक्ष्मात् परम् शान्तं पञ्चममीश्वरस्य वदनं खव्यापि तेजोमयम्